अथ वामन पुराणोक्त पितृगाथा स्तोत्रम्। इमाश्च पितरो देवा गाथा गायन्ति योगिनः। पुरुतो यदुसिंहस्य यमोघस्य तपस्विनः। अपि न स्वाकुले कश्चित् विष्णुभक्तो भविष्यति। हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः। अपि न सन्ततौ जायेत् विष्णवालयविलेपनः। सम्मार्जनं व धर्मात्मा करिष्यति च भक्तितः। अपि न सन्ततौ जातो ध्वजं केशवमन्दिरे। दास्यते देवदेवाय दीपं पुष्पानुलेपनम्। अपि न स्वाकुले भूयात् एकादश्यां हि यो नरः। करिष्यति उपवासं च सर्वपातकहानिदम्। महापातकयुक्तो वा पातकी चोपपातके। विमुक्तपापो भवते विष्णवावस्तचित्रकृत्। इमाश्च पितरो देवा गाथा गायन्ति योगिनः। पुरुतो यदुसिंहस्य यमोघस्य तपस्विनः। अपि न स्वाकुले कश्चित् विष्णुभक्तो भविष्यति। हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः। अपि न सन्ततौ जायेत् विष्णवालयविलेपनः। सम्मार्जनं व धर्मात्मा करिष्यति च भक्तितः। अपि न सन्ततौ जातो ध्वजं केशवमन्दिरे। दास्यते देवदेवाय दीपं पुष्पानुलेपनम्। अपि न स्वाकुले भूयात् एकादश्यां हि यो नरः। करिष्यति उपवासं च सर्वपातकहानिदम्। महापातकयुक्तो वा पातकी चोपपातके। विमुक्तपापो भवते विष्णवावस्तचित्रकृत्। इमाश्च पितरो देवा गाथा गायन्ति योगिनः। पुरुतो यदुसिंहस्य यमोघस्य तपस्विनः। अपि न स्वाकुले कश्चित् विष्णुभक्तो भविष्यति। हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः। अपि न सन्ततौ जायेत् विष्णवालयविलेपनः। सम्मार्जनं व धर्मात्मा करिष्यति च भक्तितः। अपि न सन्ततौ जातो ध्वजं केशवमन्दिरे। दास्यते देवदेवाय दीपं पुष्पानुलेपनम्। अपि न स्वाकुले भूयात् एकादश्यां हि यो नरः। करिष्यति उपवासं च सर्वपातकहानिदम्। महापातकयुक्तो वा पातकी चोपपातके। मुक्तपापो भवते विष्णवासच्चित्रकृत्। इति श्रीवामनपुराणे श्रीपितृगाथास्तोत्रम् सम्पूर्णम्।